अस्ति। महोदय विनयन महाविद्यालय सूरत नगरे अध्यापकः आसीत्। अधुना महोदय श्रीमती SC पटेल विनयन महाविद्यालय सादली ग्रामे अध्यापकः अस्ति। तस्य परिवारस्य भाषा अपि संस्कृत भाषा अस्ति। सः संस्कृत भारत्याः कार्यकर्ताः अपि अस्ति। अस्तु। अद्य व्याख्यानस्य विषयः भाषा प्रवेश पुस्तकस्य पाठनविधिः एव। तो अहं घनश्याम महोदयाय निवेदनं करोमि यत् व्याख्यानम् आरम्भयतु। घनश्याम भोजरिया महोदय। नमो नमः। श्रूयते रवः? महेश भाई रवः श्रूयते? ओम सरस्वत्यै नमः। सर्वेभ्यः नमो नमः। सम्प्रति इदानीम् अस्माकं गोविंद गुरु विश्वविद्यालयस्य व्याख्यान श्रेण्यां ये संलग्नाः सन्ति ते वरिष्ठाः अध्यापकाः गुरवः विद्वान् सहश्च तेषां चरणयोः पूर्वं मे वन्दनम्। मम अद्यतन विषयः वर्तते भाषा प्रवेश पुस्तक पाठनविधिः। पुस्तकम् इदं सर्वे कदाचित् द्रष्टुं शक्नुवन्ति। सम्पूर्णं संस्कृत माध्यमेन अस्ति। अस्माकं गोविंद गुरु विश्वविद्यालये पुस्तकम् इदं ये संस्कृतम् अधिकृत्य मुख्यत्वेन संस्कृतेन पठन्तः सन्ति छात्राः तेषां तृतीयवर्षे इदं पुस्तकं वर्तते। अस्य पुस्तकस्य पाठनस्य एका पद्धतिः अस्ति, एका रीतिः अस्ति। सा रीतिका तद् अहम् अद्य पाठयिष्ये। पूर्वम् एकम् अहं विज्ञापयामि यत् यः एव महाभागा चोक्सी महोदयेन केचन बिन्दवः उक्तः आसीत् यद् सरल शब्दानां प्रयोगः कथं कर्तव्यः, सरल धातूनां संभाषणाय सरल शब्दाः के इति एका सूची प्रदत्ता आसीत्। तेषां शब्दानाम् एव प्रयोगः अस्मिन् पुस्तके सरलतया निहितः अस्ति। पुनश्च तेषां शब्दानां प्रयोगेन एव अहम् अद्य अस्य पुस्तकस्य पाठनविधिं करिष्ये। यद्यपि वयम् अध्यापकाः इदानीं पर्यन्तं गुजराती माध्यमेन पाठितवन्तः, सहसा कदाचित् एवं संस्कृत माध्यमस्य पुस्तकम् आगच्छति तर्हि किञ्चित् काठिन्यं भवितुम् अर्हति। किन्तु एतस्य पुस्तकस्य पद्धतिं यदि वयम् अनुसरामः चेत् किमपि काठिन्यं नास्ति। वयं सरलतया वर्गखण्डे संस्कृतं पाठयितुं शक्नुमः। तर्हि व्याख्यानस्य आरम्भे महाकवि कालिदासस्य एकस्य श्लोकस्य उच्चारणं कृत्वा अहम् आरम्भं करिष्ये। रघुवंशे महाकविना द्वितीय श्लोकः रचितः। मंदः कवि यशः प्रार्थी गमिष्यामि उपहास्यतां प्रांशुं लभ्ये फले लोभात् उद बाहुरिव वामनः। यथा कालिदासः वदति तथा तादृशी स्थिति मम इदानीं वर्तते। तथापि यथाशक्ति यथामति अहं प्रयत्नं करिष्ये यद् सर्वेषां लाभाय इदं व्याख्यानं भवेत्। भाषाप्रवेशस्य प्रथमपाठः परिचयः वर्तते। पूर्वमहं विज्ञापयामि अत्र 50 पाठाः सन्ति। यद्यपि सर्वेपि पाठाः मया न स्वीकृताः, येन पाठेन वयम् अधिकाधिकं संस्कृतवातावरणं निर्माणं कर्तुं शक्नुमः वर्गखण्डे। अनन्तरं सरलतया पाठयितुं शक्नुमः। छात्राः अपि सरलतया अवगन्तुं शक्नुवन्ति। तादृशाः पाठाः एव मया अत्र स्वीकृताः सन्ति। तर्हि परिचयः, प्रथम पाठः परिचयः अस्माकं प्रथमं दिनं भाषाप्रवेशस्य तस्मिन् दिने वर्गखण्डे भवति। तर्हि एतं बिन्दुं अधिकाधिकं भवतु नाम संपूर्ण अवधि एकस्मिन् एव बिन्दोः गच्छेत् अस्माकं। तथापि एतं बिन्दुं पूर्णतया पाठनीयं। यथा मम नाम
घनश्यामः भवतः नाम किं? छात्रः वदति मम नाम राजेशः, भवत्याः नाम किम् इति क्रमेण वर्गखण्डे यावन्तः छात्राः सन्ति तेषां सर्वेषाम् एकेन वाक्येन परिचयः कर्तव्यः। पुनश्च ते छात्राः परस्परं स्वस्य अपि परिचयं कुर्युः। यथा मम नाम राजेशः, भवत्याः नाम किं? मम नाम रमीला, भवतः नाम किम् इति क्रमेण समग्रे वर्गखण्डे सर्वे अपि एकं संस्कृत वाक्यं वदेयुः। तथा प्रयत्नः कर्तव्यः। अनेन किं भविष्यति? प्रारम्भे एव संस्कृत वातावरणस्य निर्माणं भविष्यति। पुनश्च छात्रेषु एकः आत्मविश्वासः उद्भविष्यति यत् अहमपि संस्कृतं वक्तुं शक्नोमि, अत्र किमपि काठिन्यं नास्ति। तर्हि प्रथम पाठः परिचयः, मम नाम घनश्यामः, भवतः नाम किं, भवत्याः नाम किम् इति क्रमेण अयं बिन्दु पाठनीयः। द्वितीय बिन्दु वर्तते एकवचनं बहुवचनं, सः सा तत्, एषः एषा एतत् इति। पुनश्च तत्र सः तौ ते तत् ते तानि इति एकवचनं बहुवचनम् अस्ति। तत्र बहु अधिकं न गच्छामि, किन्तु एकवचनं बहुवचनं पाठयितुं केषाञ्चित् स्फोरकपत्राणां उपयोगं कुर्मः। यथा युवकः, युवकाः, पुनश्च भिन्नं लिङ्गं स्वीकृत्य महिला, महिलाः, पुनश्च इकारान्ते नर्तकी, नर्तक्यः, पुनश्च नपुंसकलिङ्गे कार्यानम् अथवा तु यानं, यानानि। एतेन वयं મહેશભાઈ કદાચ અવાજ નથી આવતો. દિલીપભાઈ અવાજ નથી આવતો. અવાજ અને ચિત્ર બંને નથી આવતું. હા, વિડિયો નથી આવતો. અવાજ અને ચિત્ર બંને દિલીપભાઈ આવતો નથી. હા મહેશભાઈ તમે આવ્યા સ્ક્રીન ઉપર. જવિયા સાહેબનો અવાજ એટલે ગયો છે કે એમના કનેક્શનમાં કંઈ પ્રોબ્લેમ થયું લાગે છે. હું એમને કોલ કરીશ. યસ યસ. એટલે એમના પીસી માં કઈ પ્રોબ્લેમ થયો છે આકસ્મિક, એટલે મોબાઈલ થી કનેક્ટ થાય છે. 1 મિનિટ લાગશે. ભલે ભલે. અવાજ આવતો નથી મિત્રો. હા, જે વક્તા હતા એમના નેટનો પ્રોબ્લેમ થયો છે એટલે બીજા કોલ થી વાત કરી છે. થોડી ભુજેન્દ્ર સાહેબ અવાજ જતો રહ્યો મહેશભાઈ. હા, આવે છે. વાત થઈ મારે હા. એ મોબાઈલ થી કનેક્ટ થઈ રહ્યા છે. 1 મિનિટ લાગશે. હા ડિસ્કનેક્ટ થઈ. હા આવી આવે. હા કનેક્ટ થઈ જશે. આવી ગયા. હા એડમિટ કરે. હા આવી ગયા છે. महेश श्रूयते रवः? हा, आगच्छति महोदय. वदतु. सम्यक् रूपेण आगच्छति, चिन्ता मास्तु. तर्हि बाधा नास्ति। क्षम्यताम्, तत्र सङ्गणके काचित् समस्या जाता, अतः। आमां, चिन्ता मास्तु. इदानीं सम्यक् रूपेण आगच्छति, वदतु भवान्. बाधा नास्ति। आम्. तर्हि प्रथमपाठः परिचयः वर्तते। तस्य वयं बिन्दोः उपस्थापनं कथं कर्तव्यम् इति मया उक्तं। मम नाम, भवतः नाम, पुनश्च एकवचनं बहुवचनं कथं पाठनीयं त्रिषु लिङ्गेषु। तत्र अधिकं कर्तुं वयम् एतादृशमपि एकं स्फोरकपत्रं निर्मातुं शक्नुमः।
अस्ति सन्ति इति बालकः अस्ति इति क्रमेण यद्यपि एतादृशानि उपकरणानि अस्माकं समीपे नास्ति चेत् वर्गखण्डे बहूनि वस्तूनि भवति तेषामपि उपयोगं वयं कर्तुं शक्नुमः यथा सुधाखण्डः एषः सुधाखण्डः एते सुधाखण्डाः तया रीत्या एवमेव किञ्चित् वस्तूनि यद्यपि सन्ति चेत् चमसः चमसाः बहूनि वस्तूनि एतेन क्रमेण वयं दर्शयितुं शक्नुमः युवकः युवकाः इति क्रमेण तर्हि एतया रीत्या अहम् अत्र अधिकं न गच्छामि यद्यपि विभक्तिः मया किञ्चित् सरलरीत्या पाठनीया अस्ति अतः घनश्याम भाई थोड़ो मोबाइल नजीक रखो घनश्याम भाई એટલે અવાજ થોડો સાઉન્ડ લાઉડ આવે इदानीं यस नजीक बस महोदय श्रूयते हाँ क्षमां याचे काचित् समस्या जाता अतः किञ्चित् व्यवधानम् अभवत् तर्हि पुनश्च चतुर्थः पाठः अस्ति अहं भवान् भवति इति अस्य बिन्दोः उपस्थापनं वर्गखण्डे साक्षात् अहं शिक्षकः भवान् कः भवती का एतेन क्रमेण अस्माभिः उपस्थापनं कर्तव्यम् अनन्तरं छात्राः अहं छात्रः अहं चालकः अहं युवकः इति क्रमेण छात्राः एकमेकं वाक्यं वदिष्यन्ति यद्यपि अस्माकं पार्श्वे मया पूर्वं दर्शितानि तादृशानि स्फोरकपत्राणि न सन्ति चेत् कृष्णफलके वयं केषाञ्चित् व्यवसायिनां केषाञ्चित् नेतॄणां देशभक्तॄणां नामानि लिखामः यथा इदानीम् एवं प्रदर्शयामि यत् लाल बहादुर शास्त्री कोऽपि वदति अहं लाल बहादुर शास्त्री अहं भगत सिंहः तेन क्रमेण छात्राः अहं भवान् भवति इति बिन्दोः उपयोगं कृत्वा एकमेकं वाक्यं वदिष्यन्ति पुनश्च ते छात्राः परस्परं स्वस्य परिचयम् अपि अहं शिक्षकः भवती का स्वस्य नाम वदति तथापि बाधा नास्ति अहं महेशः भवती का अहं मनीषा भवान् कः इति क्रमेण छात्राः वदन्ति चेदपि वरम् तर्हि अग्रिमः पाठः मया स्वीकृतः पञ्चमपाठः आं न किम् एतस्य बिन्दोः उपस्थापने किमपि अस्माकं पार्श्वे नास्ति चेत् सुधाखण्डः स्वीकरणीयः किम् एषः सुधाखण्डः छात्राः कदाचित् तदानीं वाक्यं मनसि न आगच्छति किं वक्तव्यं कदाचित् न अपि वदति तर्हि स्वयमेव वक्तव्यम् आम् एषः सुधाखण्डः एषः सुधाखण्डः पुनः एकवारं प्रष्टव्यं तर्हि छात्राः स्वयमेव वदिष्यन्ति आम् सः सुधाखण्डः केषाञ्चित् वस्तूनां परिचयमपि कारयामः मार्जकः किम् एषः चमसः छात्राः वदिष्यन्ति एषः चमसः न एषः मार्जकः किम् एषः मार्जकः एषः मार्जकः न एषः चमसः अत्र वयं केषाञ्चित् नेतॄणां विशेष व्यक्तीनां भावचित्राणि दर्शयितुं शक्नुमः किम् एषः चन्द्रशेखरः एषः चन्द्रशेखरः न एषः भगत सिंहः एषः सरदार महोदयः एषः सरदार महोदयः न एषः चन्द्रशेखरः इत्येन क्रमेण वयम् आं न किम् इति पाठयितुं शक्नुमः विस्तारेण तु न पाठयिष्ये केवलं किञ्चित् किञ्चित् परिचयं दत्वा अहम् अग्रे गमिष्ये पुनश्च षष्ठमपाठः अस्ति अस्ति नास्ति अस्य बिन्दोः उपस्थापनं वयं सरलरीत्या कर्तुं शक्नुमः यथा चषकः चषकः अस्ति
जलं नास्ति। किञ्चित् हास्यं कारयितुम् अन्यदपि वयं वक्तुं शक्नुमः। धनस्यूतः धनस्यूतः अस्ति, धनं नास्ति इति। तर्हि किञ्चित् छात्राणाम् आनन्दः अपि भवति। पुनश्च भिन्नेषु लिङ्गेषु वयं पाठयितुं लेखनी लेखनी अस्ति, पुनः पूरणे नास्ति। तर्हि अत्र छात्रान् अधिकं प्रयोगार्थम् एतादृशम् एकं वयं स्फोरकपत्रमपि दर्शयितुं शक्नुमः। वदन्तु किं किम् अस्ति, किं किं नास्ति। चषकः अस्ति, जलं नास्ति। वृक्षः अस्ति, फलं नास्ति। धनस्यूतः अस्ति, धनं नास्ति। इत्येन क्रमेण उपस्थापनं कृत्वा वयं छात्रेषु साक्षात् प्रश्नं कुर्मः। वदतु वर्गखण्डे किं किम् अस्ति, किं किं नास्ति, वातावरणे किं किम् अस्ति, किं किं नास्ति। तर्हि छात्राः किम् अस्ति, किं नास्ति इति निश्चयेन वदिष्यन्ति। मया अत्र ये बिन्दवः स्वीकृताः सन्ति, ते बिन्दवः तादृशाः सन्ति यत्र छात्राः अधिकाधिकं संस्कृतेन वाक्यानि वदिष्यन्ति। तर्हि एतेषाम् उपयोगः अधिकः कर्तव्यः। पुनश्च सप्तमपाठः मया स्वीकृतः, अत्र तत्र कुत्र अन्यत्र सर्वत्र एकत्र इति। तर्हि समीपवर्तिनं छात्रं प्रदर्श्य साक्षात् वक्तव्यं, रमेशः अत्र अस्ति। पुनश्च एकः छात्रः यः दूरे उपविष्टो अस्ति, अथवा एकं छात्रं वयं दूरे पूर्वं प्रेषयित्वा तथापि वक्तुं शक्नुमः, सुरेशः तत्र अस्ति। प्राधानाचार्य कुत्र अस्ति? प्राधानाचार्य अन्यत्र अस्ति। ईश्वरः सर्वत्र अस्ति। बालकाः अथवा युवकाः एकत्रः सन्ति, युवत्यः एकत्रः सन्ति इति क्रमेण उपस्थापनं कृत्वा किञ्चित् क्रीडामपि कारयितुं शक्नुमः। अत्र अत्र तत्र तत्र कुत्र कुत्र अन्यत्र अन्यत्र सर्वत्र एकत्र एकत्र। तर्हि एतेन क्रमेण वयम् अत्र तत्र कुत्र सर्वत्र अन्यत्र इति पाठयितुं शक्नुमः। अष्टमपाठः षष्ठीविभक्तिः मया स्वीकृतः। अस्य पाठस्य उपस्थापने अस्माभिः एकं छात्रं किञ्चित् दूरे प्रेषणीयः। सः दूरं गच्छति, तत्र तिष्ठति, अनन्तरं सः युवकः, तस्य नाम राजेशः। अनन्तरं साक्षात् प्रश्नः कर्तव्यः, कस्य नाम राजेशः? तस्य नाम राजेशः। कस्य नाम राजेशः? छात्राः वदिष्यन्ति तस्य नाम राजेशः। एतेन क्रमेण लिङ्गभेदार्थम् एकां विद्यार्थिनीं किञ्चित् दूरे उपविश्य, सा युवती, कस्याः नाम रमीला, कस्याः नाम रमीला, कस्याः नाम रमीला। तर्हि अनेन क्रमेण षष्ठी विभक्तेः उपस्थापनं भविष्यति। अनन्तरं एतादृशं वयं स्फोरकपत्रमपि दर्शयितुं शक्नुमः। दशरथस्य पुत्रः रामः, रामस्य पुत्रः लवः, शिवस्य पुत्रः गणेशः। षष्ठी विभक्ति अष्टमे क्रमे एव अस्ति, अतः अधिकाधिकं लिङ्गभेदः भवेत् छात्रेषु। तदर्थम् एतादृशानि भिन्न भिन्न लिङ्गानां स्फोरकपत्राणि अस्माभिः रचनीयानि। यथा इदं स्फोरकपत्रं स्त्रीलिङ्गे अस्ति। सीतायाः पति रामः, सत्यभामायाः पति कृष्णः इति क्रमेण। पुनश्च नपुंसकलिङ्गे वयं दर्शयामः चेत् रामायणस्य लेखकः वाल्मीकिः, रघुवंशस्य लेखकः कालिदासः। अधिकानि वाक्यानि रचयितुं यद्यपि अस्माकं पार्श्वे एतादृशानि स्फोरकपत्राणि न सन्ति चेत् महत्तम कृष्णफलकस्य उपयोगं वयं कर्तुं शक्नुमः। अत्रापि अहं दर्शयामि चेत् शब्दः लिखित्वा साक्षात् तत्र षष्ठी वयम् अपि कर्तुं शक्नुमः। कोशः कोशस्य, वृक्षः वृक्षस्य, माला मालायाः, धनं धनस्य इति क्रमेण। तर्हि अधिकाधिकं
शब्दज्ञानं छात्राणां भवेत् तथा कर्तव्यं। शब्दज्ञानं यद्यपि न भविष्यति चेत् छात्राः संस्कृतं न वदिष्यन्ति। अतः अधिकाधिकं शब्दज्ञानं तेषु कर्तव्यः अस्माभिः। द्वादशतमः पाठः अस्ति कः किं करोति। एतस्मात् पूर्वं वर्तमानकालस्य प्रयोगः अस्ति। सः प्रयोगः मया अत्र न स्वीकृतः अस्ति। साक्षात् कः किं करोति। किमर्थं वर्तमानकालं सर्वे अपि सरलतया पाठयितुं शक्नुवन्ति। तदर्थं वर्तमानकालप्रयोग पाठयितुम् एवमपि कर्तुं शक्नुमः यथा क्रियापदानां नामानि वयं पूर्णपत्रे लिखयित्वा छात्रेषु उच्चारणं कारयामः एतेन क्रमेण। तर्हि खादति, लिखति, पठति अथवा कृष्णफलके अपि वयं लेखितुं शक्नुमः। कः किं करोति तदर्थम् एतादृशानि यद्यपि चित्राणि भवन्ति अस्माकं पार्श्वे। कुम्भकारः घटं रचयति अथवा घटं करोति तदपि चलति। रजकः वस्त्राणि प्रक्षालयति। अधिकाधिकं व्यवसायिनां नामानि अत्र भवेयुः तथा अहं वदामि। एतादृशानि चित्राणि यद्यपि अस्माकं पार्श्वे सौचिकः सीव्यति तादृशानि, तर्हि कृष्णफलके लिखित्वा वयम् एतत् पाठयितुं शक्नुमः। अहम् अत्र दर्शयामि चेत् एतादृशः व्यवसायिनः मया सङ्गीकृत्य एवं पोस्टर् निर्मितमस्ति। एतेन माध्यमेन वयं कः किं करोति इति पाठयितुं शक्नुमः। भवन्तः द्रष्टुं शक्नुवन्ति चेत् अधिकाधिकं ज्ञानं तेषाम् एतेन माध्यमेन भवति। अस्माकं पार्श्वे अस्ति चेत् बाधा नास्ति, नो चेत् कृष्णफलके वयं एतेषां व्यवसायिनां नामानि लिखित्वा कः किं करोति इति पाठयितुं शक्नुमः। अपरं साधनम् अस्ति दूरवाणी। अस्यां दूरवाण्यां यत्किमपि वयं सर्च् कुर्मः साक्षात् आगच्छति। तर्हि सर्च् कृत्वा अपि वयं पाठयितुं शक्नुमः कः किं करोति इति। एते बिन्दवः तादृशाः सन्ति यत्र छात्राणां ज्ञानम् अधिकं भविष्यति। कः किं करोति। अनन्तरं चतुर्दशः पाठः मया स्वीकृतः अस्ति शरीर अव्ययः। शरीर अव्ययः पाठयितुं अस्माकं शरीरम् एव तत्र साधनं। तर्हि साक्षात् हस्तः, करतलः, अंगुष्ठः, कपोलः, दन्तः, तेन क्रमेण नखः, तेन क्रमेण लिंगानुसारं वयं किञ्चित् गच्छामः चेत् वरं जिह्वा, नासिका, नेत्रं, ललाटम्, उदरम् इति, पादः इति। पुनश्च एवं विपणौ अर्थात् आपणे एतादृशम् एकं चित्रमपि मिलति। अत्र वयं संस्कृतनामानि लेखयित्वा छात्रान् पाठयितुं शक्नुमः अथवा एतादृशम् एकं चार्ट् निर्माय वयं वर्गखण्डे अपि स्थापयितुं शक्नुमः। तर्हि मया एकम् एतादृशं रचितमस्ति, भवन्तः अपि शक्नुवन्ति। एतेन किमस्ति अधिकाधिकछात्राणां ज्ञानं भवितुम् अर्हति इति। तर्हि बिन्दु लघु अस्ति किन्तु पाठनं महत्वपूर्णम् अस्ति। किमर्थम् अधिकाधिक शरीरस्य नामानि छात्राः तत्र अवगन्तुं शक्ष्यन्ति। पुनश्च षोडशतमपाठः मया स्वीकृतः अस्ति कः समयः। तत्रापि घट्याः माध्यमेन पञ्चवादनं, साक्षात् एतादृशी एका पुरातना घटी अस्माकं पार्श्वे वर्तते चेत् तस्य उपयोगं कुर्मः। पञ्चवादनं, चतुर्वादनं तथा। तर्हि पाठयितुं वयं शक्नुमः। त्रिवादनम् एतेन क्रमेण, पुनश्च सपाद षड्वादनं। तर्हि एतया रीत्या वयं पाठयितुं शक्नुमः। एतादृशी घटी यद्यपि पुरातना न वर्तते चेत् एवं स्वयमपि वयं निर्माणं कर्तुं शक्नुमः। एषा घटी मया स्वयं निर्मिता अस्ति।
छात्राः अपि रक्षिष्यन्ति यद्यपि वयं वदिष्यामः चेत् तेन किमस्ति समयज्ञानं छात्राणां भविष्यति। 18तमः पाठः मया स्वीकृतः अस्ति सप्तमी विभक्तिः। अस्य बिन्दोः उपस्थापनार्थं साक्षात् वर्गखण्डे हस्ते एकं सुधाखण्डं संस्थाप्य सुधाखण्डः हस्ते अस्ति जलं चषके अस्ति तर्हि एतेन साक्षात् उपस्थापनं भविष्यति। अनन्तरं वयं स्फोरकपत्रमाध्यमेन छात्रान् पाठयितुं शक्नुमः। फलं कुत्र अस्ति, फलं वृक्षे अस्ति, मीनः कुत्र अस्ति, शिक्षकः कुत्र अस्ति, तर्हि एतेन छात्राणां सप्तमी विभक्तेः अभ्यासः भविष्यति। स्फोरकपत्र यदि वयं निर्माणं कुर्मः चेत् बहु उत्तमम्। अन्यथा मया पूर्वम् उक्तं वयं कृष्णफलकस्य अधिकाधिकम् उपयोगं कुर्मः। सप्तमी विभक्तेः बिन्दुः अस्ति, तत्र विशिष्टाः शब्दाः दत्ताः सन्ति। उपपद विभक्ति अपि वयं वक्तुं शक्नुमः। तत्र प्रीति स्नेह भक्ति आदर तत्रापि छात्रा अस्माभिः पाठनीया। मम संस्कृते प्रीतिः, भीमस्य भोजने रुचिः तथा छात्रस्य तथा एतेन क्रमेण वयं प्रीति स्नेह भक्ति आदर विनय इत्यादि पाठयितुं शक्नुमः। अनन्तरं 20 कुशल निपुणाभ्याम् अपि एक बिन्दुः मया विस्मृतः, पुनः अत्र आनयामि। रामः व्यवहारे कुशलः, शिक्षकः पाठने निपुणः, व्यवहार कुशल निपुणादीनां योगे अपि सप्तमी भवति। अस्माकं पुस्तके एते बिन्दवः दत्ताः एव सन्ति अत्र। अतः मया इदानीम् एतादृशानि स्फोरकपत्राणि रचितानि सन्ति। एतेन स्फोरकपत्रेण माध्यमेन वयं कठिनं बिन्दुम् अपि पाठयितुं शक्नुमः। पुनश्च एतं बिन्दुम् अधिकं पाठयितुं भवान् कुत्र निपुणः, एकं प्रश्नं कृत्वा छात्राः अधिकाधिकं वाक्यानि वदेयुः, तथा कर्तव्यं। पुनश्च भवतः कुत्र रुचिः, कस्मिन् रुचिः, तर्हि छात्राः एकमेकं वाक्यं निश्चयेन वदिष्यति। मम क्रीडायां रुचि, मम पठने रुचि, मम शयने रुचि, भवतु नाम यत्किमपि वदेत्। पुनश्च एकम् अत्र ध्यानं दातव्यं यत् छात्राणां बहु शब्दज्ञानं न भवति। अतः छात्राः किञ्चित् काठिन्यमपि अनुभवति यत् अहं संस्कृतं न जानामि, यत् किं वदामि इति। कोऽपि तर्हि गुजराती भाषाया अपि वदति चेत् बाधा न। यदा कोऽपि छात्रः वदति यत् मम मोबाइल अत्र रुचि, तर्हि अस्माभिः साक्षात् तस्य संस्कृतं कर्तव्यं, मम दूरवाण्यां रुचिः इति। तर्हि एतेन क्रमेण वयं रुचि अर्थानां निपुण अर्थानां प्रयोगं कर्तुं शक्नुमः। पुनश्च 20तमः पाठः मया स्वीकृतः अस्ति। अद्य श्वः परश्वः प्रपरश्वः, अद्य ह्यः परह्यः प्रपरह्यः। एतस्य बिन्दोः उपस्थापनं यदा वयं वर्गखण्डं गच्छामः तस्मिन् दिने यो कोऽपि वारः अस्ति तस्य नाम उक्त्वा, यथा अद्य सोमवासरः, अद्य कः वासरः, अद्य सोमवासरः, श्वः मंगलवासरः, श्वः कः वासरः, श्वः मंगलवासरः, प्रपरश्वः बुधवासरः, परश्वः बुधवासरः, प्रपरश्वः गुरुवासरः। इत्येन क्रमेण अद्य सोमवासरः, ह्यः रविवासरः, परह्यः शनिवासरः, प्रपरह्यः शुक्रवासरः। एतन्निमित्तं स्फोरकपत्रस्य अपि उपयोगं वयं कर्तुं शक्नुमः। अद्य श्वः परश्वः प्रपरश्वः, अद्य ह्यः परह्यः प्रपरह्यः। अत्र एतस्य बिन्दोः पाठने एका क्रीडा अपि वयं कारयितुं शक्नुमः। यथा अद्य श्वः, श्वः परश्वः प्रपरश्वः, पुनश्च
शिक्षकेन तत्र मौनेन स्थातव्यं, केवलम् अभिनयमेव कुर्यात् तर्हि छात्राः वदिष्यन्ति अद्य पुनश्च श्वः पुनश्च एकं त्यक्त्वा साक्षात् एवं कुर्मः चेत् हास्यस्य वातावरणमपि निर्माणं भविष्यति। छात्राः प्रपरस्वस्थाने परश्वः वदिष्यन्ति, किन्तु वयं तत्र तस्य परिष्कारं कृत्वा अभिनयेन पाठयिष्यामः। पुनश्च 24तमः पाठः मया स्वीकृतः अस्ति द्वितीया विभक्ति। अस्य बिन्दोः उपस्थापने उत्पीठिकायाम् अस्माभिः कानिचन वस्तूनि स्थापितानि सन्ति, यथा पुस्तकम् अस्माकं भवति, अस्माकं लेखनी भवति, अस्माकं सुधाखण्डः भवति, मार्जकः भवति। तर्हि एकं वस्तुं स्वीकृत्य एवं किञ्चित् दृष्ट्वा छात्रेषु वक्तव्यम्, अहं मार्जकं पश्यामि। अहं कं पश्यामि? अहं मार्जकं पश्यामि। अहं सुधाखण्डं पश्यामि। तर्हि सुधाखण्डः सुधाखण्डं, मार्जकः मार्जकम्। एतेन क्रमेण तस्य उपस्थापनं कृत्वा भवन्तः वर्गखण्डे किं किं पश्यन्ति एकमेकं वाक्यं वदन्तु। तर्हि छात्राः एकमेकं वाक्यं भवतूनां तत्र दृष्टातुः एव भवति, किन्तु द्वितीया विभक्तेः आरम्भः भविष्यति। अत्र त्रिषु लिङ्गेषु शब्दाः मया लिखिताः सन्ति। कोशः कोशं, माला मालां, यानं धनं धनं। तर्हि एतेन द्वितीया विभक्ति कथं योजनीया? कोशः कोशं, माला मालं। तर्हि छात्राः तस्य उपयोगं करिष्यन्ति। पुनश्च स्फोरकपत्रेण अपि वयं पाठयितुं शक्नुमः। सः पुस्तिकां पठति, सः पाठं पठति, सः श्लोकं पठति इति। तर्हि एतेन क्रमेण वयं द्वितीयां पाठयितुं शक्नुमः। अधिकाधिकं स्फोरकपत्रस्य अधिकाधिकशब्दानाम् उपयोगम् अस्माभिः कर्तव्यः। पुनश्च 28तमः पाठः मया अत्र स्वीकृतः अस्ति पंचमी विभक्ति इति। तर्हि अस्य बिन्दोः पाठने अपि वर्गखण्ड एव अस्माकं प्रमुखं साधनम्। अहं वारं वारं वदामि, किमर्थं प्रतिदिनम् एतादृशानि एतत्तु मम व्याख्यानमध्ये आसीत्, अतः एतादृशानि वस्तूनि मया अत्र सन्धिकृतानि। यद्यपि वर्गखण्डं नयामः चेत् बहु उत्तमः, सुवर्णेषु सुगन्धः इति अहं वदामि, किन्तु यत् न भवति चेत् वर्गखण्ड एव अस्माकं साधनं। हस्ते एकं सुधाखण्डं संस्थाप्य एवं पातयित्वा हस्तात् सुधाखण्डः पतति। लेखनी भवति, तर्हि हस्तात् लेखनी पतति। तर्हि कस्मात् किं पतति एतस्य उपस्थापनं भविष्यति। अनन्तरं स्फोरकपत्रेण कस्मात् किं किं पतति अथवा तो भवति एकम् उदाहरणं वयं दास्यामः। यथा पर्णं वृक्षात् पतति। अनन्तरं छात्राः स्वयं वदेयुः तथा कर्तव्यं। स्फोरकपत्रस्य माध्यमेन वयं छात्रान् पाठयामः, छात्राः निश्चयेन वदिष्यन्ति। पुनश्च अहं पुनः वदामि, अत्र वयम् अकारान्त आकारान्त अनन्तरं नपुंसकलिङ्ग मकारान्त त्रयाणां लिङ्गानाम् एव उपयोगं कुर्मः। पुनश्च तर्हि बाधा न। अस्माकं पुस्तके तु इकारान्त उकारान्त ऋकारान्त सर्वा अपि कारान्तः दत्ताः सन्ति, किन्तु छात्राणां मनसि संस्कृतं प्रस्थापयितुं सरलशब्दानां सरललिङ्गानाम् उपयोगः अस्माभिः कर्तव्यः। अतएव मया स्फोरकपत्रे अकारान्त आकारान्त अनन्तरम् इकारान्त इति एव लिङ्गा शब्दाः स्वीकृताः सन्ति। पुनश्च पंचमीम् अधिकं पाठयितुं कः कुतः आगच्छति अथवा कस्मात् आगच्छति कस्मात् गच्छति, अत्र एकं नाम वयं योजयामः। यथा रामः भोजनालयात् कुत्र गच्छति? तर्हि रामः भोजनालयात् उद्यानं गच्छति, उद्यानात् पुस्तकालयं गच्छति, पुस्तकालयात् आपणं गच्छति, आपणात् वित्तकोशं गच्छति। तर्हि एतेन माध्यमेन गमन आगमनस्य योगे यथा पंचमी भवति, कुतः आनयति कस्मात् आगच्छति
एतस्य अपि उपस्थापनं भविष्यति। छात्राः अपि सरलतया एतद् पञ्चमी विभक्तिम् अवगमिष्यन्ति। पुनश्च पंचमी विभक्ति अनन्तरं एकः बिन्दुः वर्तते तः पर्यन्तम्। अत्र पूर्वम् अस्माभिः समयः पाठितः, तर्हि तः पर्यन्तं बिन्दु पाठने अस्माकं बाधा न भविष्यति। क्षम्यताम्, भयस्थाने पंचमी एतस्य एकं स्फोरकपत्रं मया रचितम् आसीत्। एतादृशं विधातोः यथा जयेशः सर्पात् बिभेति, सीता राक्षसात् बिभेति, तर्हि भयस्थाने पंचमी भवति इत्यस्य पाठनार्थं वयम् एतादृशं स्फोरकपत्रं निर्मातुं शक्नुमः। यथा कन्या गृहबोधिकायाः बिभेति तथा तः पर्यन्तं बिन्दु पाठयितुं वयं दिनचर्यां पाठयामः। यथा कस्यचित् नाम स्वीकृत्य राजेशः पञ्चवादनतः षड्वादनपर्यन्तं योगासनं करोति। राजेशः कदा किं करोति? तर्हि छात्राः स्वयं वदेयुः। राजेशः षड्वादनतः सप्तवादनपर्यन्तम् अध्ययनं करोति। राजेशः सार्धसप्तवादनतः अष्टवादनपर्यन्तं स्नानं करोति। अनेन किं भविष्यति? तः पर्यन्तम् इत्यस्य बिन्दोः उपस्थापनमपि भविष्यति। पुनश्च तेषां पुनः स्मरणं समयस्य, यथा 5, 6, सार्ध 7, सपाद 8 इत्येषां, यथा पादुन 5 इत्येषां पुनः एकवारं तेषां पुनः स्मरणं भविष्यति। अनेन माध्यमेन कार्यं द्वयं वयं साधयितुं शक्नुमः। 30तमः पाठः मया स्वीकृतः अस्ति वारम् अद्यारभ्य। बिन्दुः नाम एव अस्ति वारम् अद्यारभ्य। एतस्य उपस्थापने वयं किं कुर्मः? कृष्णफलके रिक्तं कृष्णफलकं भवति, तत्र पञ्चवारं वयं राम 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 इति लिखामः। अनन्तरं साक्षात् प्रश्नः कर्तव्यः, मया कतिवारं राम लिखितं? छात्रः वदिष्यति पञ्चवारं। द्विवारम् अधिकं योजयतु। इदानीं कतिवारं? छात्रः वदिष्यति 7 वारम्। इतोपि 3 वारं योजयतु। कतिवारं? 10 वारम्। अनेन वारं शब्दस्य एकवारेण एव अहं वदामि चेत् उपस्थापनं भविष्यति। तर्हि एतया रीत्या पञ्चवारं वा षड्वारम् अस्माकं रुचि अनुसारं वयं लिखामः। कतिवारं लिखितं? पञ्चवारं। तर्हि छात्रः साक्षात् वदिष्यति पञ्चवारं राम शब्दः लिखितवान्। अनन्तरं भवान् अहम् एकवारं भोजनं करोमि, अहं 3 वारं भ्रमणं करोमि। तर्हि एतेन माध्यमेन वयं वारं शब्दं पाठयितुं शक्नुमः। छात्रः अत्र भवान् कतिवारं किं किं करोति एतद् अस्माभिः प्रष्टव्यः। छात्रः तस्य उत्तरं दद्युः। एतस्य एव अग्रिमतमः बिन्दुः अस्ति अद्य आरभ्य। अद्य आरभ्य अहं 5 वाक्यानि संस्कृतेन वदिष्यामि। अद्य आरभ्य अहं 5 वाक्यानि संस्कृतेन वदिष्यामि। भवान् अद्य आरभ्य किं किं करिष्यति? भवती अद्य आरभ्य किं किं करिष्यति? तर्हि एकम् एकं वाक्यं ते वदन्तु। भवतु नाम अस्माभिः सहायता तत्र कर्तव्या भविष्यति। यद् वदतु अद्य आरभ्य अहं सत्यं वदिष्यामि, अद्य आरभ्य अहं बहु दूरदर्शनं न पश्यामि द्रक्ष्यामि इति। तर्हि अद्य आरभ्य तत्र वारमपि शब्दः आगमिष्यति। तर्हि एतेन क्रमेण वयं वारम् अद्य आरभ्य इति बिन्दुं पाठयितुं शक्नुमः। 31तमः पाठः अस्ति शीघ्रं मन्दम्। एतस्य बिन्दोः उपस्थापने अस्माभिः वर्गखण्डात् किञ्चित् शीघ्रं चलित्वा अहं शीघ्रं गच्छामि, पुनश्च मन्दं मन्दम् आगत्य अहं मन्दम् आगच्छामि। शीघ्रं मन्दम् एतस्य उपस्थापनं भविष्यति। अनन्तरं यधिकानि वाक्यानि वयं तत्र योजयामः चेत् नो चेत् एवम् एकं स्फोरकपत्रं कः कथं गच्छति? तर्हि
छपः मंदं गच्छति, शशकः शीघ्रं। पुनश्च अत्र अस्ति उच्चैः शनैः। उच्चैः शनैः बिन्दुः उपस्थापनार्थं किञ्चित् उच्चैः उक्त्वा अहम् उच्चैः वदामि, पुनश्च किञ्चित् शनैः उक्त्वा अहं शनैः वदामि, अहम् उच्चैः गायामि, अहं शनैः गायामि। भवान् किं कथं कथं किं करोति तर्हि एकमेकं वाक्यं ते छात्राः वदेयुः उच्चैः शनैः इत्यस्य प्रयोगेन। अनन्तरम् अत्र एकः अस्ति सम्यक्। सम्यक् इत्यस्य उपस्थापने सचिनः सम्यक् क्रिकेट् क्रीडति, लता मंगेशकरः सम्यक् गायति, अमिताभ महोदय सम्यक् अभिनयं करोति। अस्माकं वर्गखण्डे काचित् उत्तमा छात्रा अस्ति, उत्तमः छात्रः अस्ति, तदानीं तस्य नामपि अस्माभिः स्वीकरणीयः। यथा रमीला सम्यक् लिखति, राजेशः सम्यक् सम्भाषणं करोति इदानीं। तर्हि एतेन माध्यमेन वयं सम्यक् इति बिन्दुं पाठयितुं शक्नुमः। अग्रे 37तम पाठः अस्ति चतुर्थी विभक्ति। एतस्य उपस्थापनार्थं कक्षास्थेषु छात्रेषु एकस्य छात्रस्य समीपं गत्वा अहं महेशाय पुस्तकं ददामि, अहं महेशाय पुस्तकं ददामि। अनन्तरं साक्षात् प्रश्नः कर्तव्यः, अहं कस्मै पुस्तकं ददामि? महेशाय इति। तर्हि महेशाय इत्यस्य शब्दस्य चतुर्थी विभक्तेः तत्र उपस्थापनं भविष्यति। पुनश्च एकां छात्रां उपयुज्य तत्र तस्याः सकाशं गत्वा अहं रमीलायै लेखनीं ददामि, अहं कस्यै लेखनीं ददामि? रमीलायै इति। तर्हि राजेशाय रमीलायै इति वाक्यस्य उपस्थापनं भविष्यति। अनन्तरं स्फोरकपत्रस्य उपयोगं वयं कुर्मः। यच्चेत् लता कस्मै कस्यै च किं किं ददाति, एकमेकं वाक्यं छात्राः तत्र वदेयुः। लता बालकाय मधुरं ददाति, लता गोपालाय लेखनीं ददाति। इत्येन क्रमेण वयं पाठयितुं शक्नुमः। अत्र किञ्चित् विशेषः प्रयोगः अस्ति, क्रुद् द्रु ईर्षा असूया इति प्रयोगः। तत्र पुनश्च तेषाम् उपयोगम् अपि अत्र आवश्यकः। यथा रावणः कः कस्मै कुप्यति, क्रुध्यति, गृह्यति, ईर्षयति, असूयति इति। रावणः रामाय क्रुध्यति, कंसः कृष्णाय क्रुध्यति। तर्हि स्फोरकपत्र माध्यमेन अधिकाधिकं वयं वाक्याभ्यासं छात्रेषु कारयामः। चतुर्थी विभक्तेः एकं महत्वपूर्णं बिन्दुः वर्तते रोचते इति। तर्हि कस्मै कस्यै वा किं किं रोचते? यथा राजेशः राजेशाय संस्कृतं रोचते, भीमाय भोजनं रोचते, तथा महिलायै शाटिका रोचते, सीतायै रामः रोचते, भवत्यै पठनं रोचते इति। तर्हि अनेन क्रमेण सम्यक् उपस्थापनं कर्तुं वयं शक्नुमः। इदानीं छात्रेषु वयं पृच्छामः, भवान् वदतु, भवन्तः वदन्तु, भवत्यः वदन्तु, किं किं भवते किं किं रोचते, भवत्यै किं किं रोचते। तर्हि एकमेकं वाक्यं ते भवतां गुजराती भाषायामपि वदतु, तस्य संस्कृतकरणं वयं तदानीं करिष्यामः। किन्तु छात्राणां मुखात् रोचते इति शब्दप्रयोगः तत्र भवेत्। अनन्तरं साक्षात् 41तम पाठः मया स्वीकृतः अस्ति, तृतीया विभक्ति इति। एतस्य बिन्दोः उपस्थापनार्थं वयम् एकं सुधाखण्डं स्वीकृत्य कृष्णफलके किमपि लिखामः। अहं सुधाखण्डेन लिखामि। केन लिखामि तावदेव प्रष्टव्यं। छात्राः वदिष्यन्ति सुधाखण्डेन। सुधाखण्डेन इति अस्माकं प्रयोगः तत्र भवतु। अहं चमसेन खादामि, अहं
चमसेन खादामि। पुनश्च तत्र लिङ्गभेदार्थं वयम् एवमपि कर्तुं शक्नुमः। अहं छुरिकया कर्तयामि, छुरिकया कर्तयामि। अहं लेखन्या लिखामि, लेखन्या लिखामि। तर्हि भिन्न भिन्न लिङ्गानां तत्र उपस्थापनमपि भविष्यति। अनन्तरं पूरकपत्रस्य पुनश्च उपयोगं वयं कुर्मः। बालकः भक्त्या पूजां पश्यति, पुनश्च बालकः श्रद्धया पाठं पठति इति क्रमेण। यद्यपि वारं वारम् अहं वदामि, अस्माकं पार्श्वे पूरकपत्रं नास्ति चेत् कृष्णफलकस्य वयम् उपयोगम् अधिकाधिकं कुर्मः। तृतीया विभक्त्याम् एव पुनः बिन्दुद्वयं महत्त्वपूर्णमस्ति, सह योगे तृतीया विना योगे तृतीया। एतस्यापि पाठनं बहु महत्त्वपूर्णमस्ति। तर्हि वर्गखण्डे सह इत्यस्य बिन्दुः उपस्थापनार्थम् एकं छात्रं साकं स्वीकृत्य अहं महेशेन सह गच्छामि, पुनश्च आगत्य अहं महेशेन सह आगच्छामि इति। पुनश्च अभिनयं वयम् अपि कारयितुं शक्नुमः। महेशेन सह खादामि, महेशेन सह पीबामि। स्फोरकपत्रस्य उपयोगं कुर्मः। कः केन सह किं किं करोति इति। तर्हि पिता पुत्रेण सह गच्छति, रामः इति मोहनेन सह पठति इति। तर्हि स्फोरकपत्रस्य उपयोगं कुर्मः अथवा कृष्णफलकस्य इति। अनन्तरं विना इति प्रयोगः अस्ति। तर्हि तदानीमपि अस्माकं पार्श्वे चषकः अस्ति चेत् जलं दर्शयित्वा जलेन विना जीवनं नास्ति। तर्हि विना शब्दस्य प्रयोगः तत्र उपस्थापनं भविष्यति। पुनश्च एकं स्फोरकपत्रम् एवं निर्मीय जलेन विना, केन विना किं नास्ति, जलेन विना जीवनं नास्ति, सूर्येन विना प्रकाशः नास्ति। एतेन माध्यमेन वयं विना प्रयोगं पाठयितुं शक्नुमः। तर्हि पुनश्च छात्रेषु अस्माभिः प्रश्नः कर्तव्यः, तेन विना किं किं न भवति। एकमेकं वाक्यं वदन्तु, छात्राः निश्चयेन वदिष्यन्ति। क्लिष्टानां रूपाणाम् उच्चारणार्थं वयम् एतादृशमपि एकं स्फोरकपत्रं निर्माणं कर्तुं शक्नुमः। एतानि क्रियापदानि किञ्चित् क्लिष्टानि सन्ति। तर्हि एतानि क्रियापदानि अपि ते स्फोरकपत्रमाध्यमेन पठेयुः इति मम आशयः। पुनश्च अत्र एक मम पार्श्वे चार्ट् वर्तते, तत्र सर्वाः विभक्तयः सन्ति। एतेन माध्यमेन वयं सर्वाः अपि विभक्तयः वयं पाठयितुं शक्नुमः। तर्हि एतादृशानि उपकरणानि वयं स्वीकुर्मः चेत् संस्कृतपाठने आनन्दः भविष्यति। भाषाप्रवेशे 50 पाठाः सन्ति, किन्तु मया एतावतः पाठाः एव स्वीकृताः सन्ति। समयः इदानीं गच्छन् अस्ति। मम व्याख्यानम् अत्र एव किञ्चित् उक्त्वा विरमामि। यथा अस्माकं विश्वविद्यालये भाषा पुस्तकं पाठ्यते, तथा अन्येषु विश्वविद्यालयेषु अपि मुख्यत्वेन ये संस्कृतविषयं मुख्यत्वेन पठन्तः सन्ति, तेषु छात्रेषु तेषां छात्राणां जीवा उपरि संस्कृतम् आनेतुं एतादृशं पुस्तकम् अभ्यासक्रमे आवश्यकः। तेन एव छात्राः संस्कृतं गमिष्यन्ति, संस्कृतम् अवगमिष्यन्ति, संस्कृतसम्भाषणं करिष्यन्ति। अतः मम निवेदनमस्ति यद् आगामिषु वर्षेषु अस्माकं गुजरातस्य सर्वेषु अपि विश्वविद्यालयेषु भाषाप्रवेशसदृशं किमपि पुस्तकं सम्भाषणनिमित्तम् आगच्छेत्, तथा अस्माभिः प्रयत्नः कर्तव्यः। अनन्तरं पुनः एकवारं वदामि, अस्य पुस्तकस्य पाठने किमपि काठिन्यं नास्ति, बस एतादृशी एका पद्धतिः आवश्यकी। पुनश्च अत्र भवन्तः द्रष्टुं शक्नुवन्ति, अत्रापि सर्वाणि फलकानि
संस्कृतेन एव रचितानि सन्ति। यदा ऑगस्ट मासे संस्कृतदिनं संस्कृतसप्ताह आगच्छति तदा सप्ताहनिमित्तं एतादृशी प्रदर्शनीम् अपि वयं योजयितुं शक्नुमः। एतेषाम् उपयोगेन वयं पाठयितुं शक्नुमः। अधिकं न वदामि, मम व्याख्यानम् अत्र एव विरमामि। अस्तु, जयतु संस्कृतं, जयतु भारतम्। अहं कामये यत् अद्यतनं मम व्याख्यानं सर्वेभ्यः अरोचत्। पुनश्च कुत्र दोषः कुत्र क्षतिः इति भवन्तः मां दूरवाणीं कृत्वा वक्तुं शक्नुवन्ति। आगामिषु दिनेषु अहं परिष्कारं कृत्वा तत्र समीचीनं करिष्ये। महेश भाई। उत्तमं, महोदयेन बहु सम्यक् रीत्या भाषाप्रवेशपुस्तकस्य पाठनविधिः पाठिता। इदानीम् अस्य व्याख्यानस्य व्याख्यानाय अध्यक्षमहोदयाय व्यासमहोदयाय निवेदयामि। मान्यवराः व्यासमहोदयाः, भरतव्यासमहोदयाः। सर्वेभ्यः नमो नमः। श्री गोविंद गुरु विश्वविद्यालय गोधरा तथा संस्कृत अध्यापक परिवार द्वारा आयोजित अस्यां व्याख्यानमालायाम् अद्य श्री घनश्याम भोजव्या महोदयस्य बहु सुंदरं निदर्शनम् आसीत्। अस्माभिः कथं वर्गखण्डे पाठनीयम् इति सम्यक् रीत्या सरल पद्धत्या निदर्शनं कारितवान्। सर्वप्रथमम् अहं भवतां सर्वेषां हार्दं स्वागतं करोमि। एका पंक्ति वदामि। सर्वधर्मान् परित्यज्य संस्कृतं शरणं व्रज। साम्प्रतं एषः कालः समयात् यत् कोऽपि पृच्छति अस्मभ्यं महोदय भवतः धर्मः कः, तदा वयं किं वदामः? हिन्दुधर्मः, शैवधर्मः, वैष्णवधर्मः। किन्तु न, अहं यथा गीतायाः एका उक्ति उक्तवान्, सर्वधर्मान् परित्यज्य संस्कृतं शरणं व्रज। अस्माकं साम्प्रतं दायित्वमस्ति, समाजस्य दृष्टिः अस्माकं प्रति अस्ति। न केवलं समाजस्य किन्तु सम्पूर्ण विश्वस्य दृष्टिः अस्माकं प्रति अस्ति। अर्थात् ये संस्कृतस्य अध्यापकाः सन्ति, संस्कृतस्य शिक्षकाः सन्ति, तान् प्रति संस्कृतस्य अध्यापकाः पाठयन्तः सन्ति। भारतस्य गुजराते, कश्मीरे, महाराष्ट्रे, किन्तु संस्कृतं कया पद्धत्या केन माध्यमेन पाठयन्ति। अद्य वयं तस्य अनुभवं कृतवन्तः। घनश्याम भाई भोजव्या सरल पद्धत्या केवलं 50 निमेषमध्ये एव अर्धपुस्तकस्य निर्दर्शनं कारितवान्। अस्माकं महाविद्यालये वयं वर्गं प्रति गच्छामः तदा 10 निमेषपर्यन्तं वयं केवलं 10 वाक्यानि वदामः। अस्मान् पुरतः ये छात्राः सन्ति तेभ्यः वयं परिचयद्वारा प्रारम्भं कुर्मः। यथा महोदय उक्तवान्, भवतः नाम किम् अस्ति? भगिनी भवत्याः नाम किम् अस्ति? मम नाम भरतः, मम नाम रमेशः, मम नाम दीपिका, मम नाम राधा इति प्रत्युत्तरं छात्राः ददति एव। किन्तु इदानीं किम् अस्ति? प्रायः अस्माकं मनसि किञ्चित् भयः अस्ति, शङ्का अस्ति। किम् अहं संस्कृतं पाठयितुं शक्नोमि संस्कृतमाध्यमेन? आम्, अवश्यं वयं सर्वे पाठयितुं शक्नुमः। केवलं तदर्थं वयं समयदानं कुर्मः। यथा घनश्याम भोजव्या जन्मतः न पठित्वा गतवान् अस्ति, अहं जन्मतः पठित्वा न गतवान् अस्ति, किन्तु वयं सर्वे प्रयत्नं कृतवन्तः, तदर्थं समयदानं कृतवन्तः। इदानीं लॉकडाउन समय अस्ति,
अर्थात अमूल्य समय ईश्वर अस्मभ्यं दत्तवान् अस्ति। तस्य सदुपयोगं कुर्मः चेत् वयं जुलै मासे वा आगस्ट् मासे अस्माकं वर्गं प्रति गच्छामः, तदा वयं प्रारम्भं कुर्मः एकं श्लोकम् उक्त्वा। यथा एकं श्लोकमस्ति, अहं वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं, वन्दे संस्कृतमातरम्। अस्माकं माता अस्ति संस्कृत माता, अस्माकं जननी अस्ति संस्कृत माता। इदानीं सा बहु दुःखिता अस्ति। किमर्थं? मातुः पुत्राः सन्ति, मातुः पुत्र्यः सन्ति, ताः पुत्र्यः ते बालकाः ते पुत्राः संस्कृतेन व्यवहारं न कुर्वन्ति, संस्कृतेन न वदन्ति। अतः माता बहु दुःखिता अस्ति। तदर्थम् अहम् एका लघु वार्तां कथयामि। एकः लघु ग्रामः अस्ति। ग्रामे एका वृद्धा माता अस्ति। मातुः 4 पुत्राः सन्ति, सर्वे व्यवसायं कुर्वन्ति। एकस्मिन् दिने माता वर्तमानपत्रं पठति। बृहदक्षरे लिखितमस्ति, भारतस्य उपरि आतङ्कवादिनाम् आक्रमणम्। अनन्तरं द्वितीया पङ्क्ति माता पठति, ओ भारतदेशे सैनिकानाम् आवश्यकता अस्ति। माता शीघ्रमेव ज्येष्ठं पुत्रम् आह्वयति, हे दीपक आगच्छतु, भवान् सैनिक भवतु, रणाङ्गणं गच्छतु। सः ज्येष्ठः पुत्रः रणाङ्गणं गच्छति, प्रशिक्षणं स्वीकरोति, आतङ्कवादिभिः सह युद्धं करोति, किन्तु अन्ते सः पुत्रः अपि वीरगतिं प्राप्तवान्। एवं द्वितीयं पुत्रं माता प्रेषितवती, तृतीयं पुत्रं प्रेषितवती, 3 पुत्राः वीरगतिं प्राप्तवन्तः। अन्ते 4थः पुत्रः एकः अवशिष्टः। ग्रामस्य सज्जनाः, युवकाः, युवत्यः, वृद्धाः, मातरः, बालकाः सर्वे मातुः गृहं प्रति आगच्छन्ति। माता दूरतः पश्यति, ओ ततः किमर्थं मम गृहं प्रति आगच्छन्ति जनाः? सर्वे आगत्य वदन्ति, हे माता, भवती 4थं पुत्रं मा प्रेषयतु। माता सर्वेषां वचनं शृणोति, किन्तु मनसि यत् आसीत् तदेव करोति। सर्वे जनाः विश्वासपूर्वकं गच्छन्ति। अन्ते माता 4थं पुत्रमपि रणाङ्गणं प्रेषयति। 1 मासं 2 मासं व्यतीतं भवति। तदनन्तरम् एकस्मिन् दिने माता वर्तमानपत्रं पठति। वर्तमानपत्रे लिखितमस्ति बृहदक्षरैः, भारतस्य विजयः, भारतस्य विजयः। मातुः मनसि आनन्दः समायातः, ओ भारतस्य विजयः। किन्तु अनन्तरं सा पठति, के भारतीय सैनिकाः वीरगतिं प्राप्तवन्तः। 1 2 3 4 5 6 7 8 9 10 11। ओ 11मो पुत्रः विनयः वीरगतिं प्राप्तवान्। माता रोदनं करोति। एतत् समाचारं श्रुत्वा पठित्वा ग्रामस्य सज्जनाः, नार्यः, महिलाः, वृद्धाः सर्वे पुनः मातुः गृहम् आगच्छन्ति। मातरं पश्यन्ति, वदन्ति, अरे मूर्खी, वयम् उक्तवन्तः न प्रेषयतु, न प्रेषयतु, इदानीं व्यर्थं विलापं करोति। माता शनैः शनैः शान्तचित्तेन वदति, हे सज्जनाः, हे सन्नार्यः, हे युवकाः, हे युवत्यः, भवन्तः मम दुःखं जानन्ति। मम मनसि किमस्ति, कस्य दुःखमस्ति? मम 3 पुत्राः वीरगतिं प्राप्तवन्तः, तस्य लेशमात्रमपि दुःखं नास्ति।
मम चतुर्थः पुत्र विगतिं प्राप्तवान् तस्य लेशमात्रं दुःखं नास्ति, किन्तु मम पञ्चमः पुत्र नास्ति तस्य दुःखं मनसि अस्ति। यदि अस्ति तर्हि कथयामि, हे पुत्र गच्छतु सैनिक भवतु। तदानीं वातावरणं परिवर्तितं भवति, सर्वेषां नेत्रयोः अश्रूणि आगच्छन्ति, गंगा यमुना वहति, सर्वेषां मनसि दुःखं भवति। एषा माता माता न, एषा साक्षात् एका देवी अस्ति। कीदृशी भक्ति अस्ति देशं प्रति, कीदृशी निष्ठा अस्ति अस्माकं मनसि। वयं मूर्खाः, एषा माता न मूर्खी। अन्ते सर्वे क्रमशः वदन्ति, हे माता चिन्तां न करोतु, वयं सर्वे भवत्याः पुत्राः, भवत्याः पुत्र्यः स्मः, वदतु वयं किं कुर्मः। चिन्तां न करोतु, भवतु भवत्याः चत्वारः पुत्राः वीरगतिं प्राप्तवन्तः, किन्तु वयमपि सैनिकाः भवामः, वदतु वयं किं कुर्मः। तदा माता वदति, सत्यं। सर्वे वदन्ति, आम् सत्यम्। एका पंक्ति माता वदति, पठतु संस्कृतं वदतु संस्कृतं। सर्वे अंगीकुर्वन्ति। अनन्तरं तस्मिन् ग्रामे शिबिरस्य आयोजनं भवति। शिबिरे सर्वे प्रतिदिनं घण्टाद्वयम् आगच्छन्ति। एकस्मिन् मासे एव सम्पूर्णग्रामः संस्कृतग्रामः भवति। सर्वे जनाः संस्कृतेन वदन्तः सन्ति। इदानीं तादृशं भारते अपि, यथा दक्षिण भारते कर्णाटके मत्तूरु ग्राम अस्ति, होसाल्ली ग्राम अस्ति, मोहद ग्राम अस्ति, मध्यप्रदेशे जिरी ग्राम अस्ति। अहं तु साक्षात् मत्तूरु ग्रामं गतवान् अस्मि, तत्र दर्शनं कृतवान् अस्मि, सर्वैः सह संस्कृत भाषायां वार्तालापं कृतवान् अस्मि। सर्वे जनाः संस्कृतेन व्यवहारं कुर्वन्ति। ते कख इति टिप्पणी पुस्तिकायां लेखनं कर्तुं न शक्नुवन्ति स्म, किन्तु ते संस्कृत भाषायां धाराप्रवाहेण वक्तुं शक्नुवन्ति। किं कारणम्? एका माता अस्ति। एका माता किं कर्तुं न शक्नोति, तथैव वयम् अध्यापकाः किं कर्तुं न शक्नुमः। एका निरक्षरा माता अपि जो यदि ग्रामे परिवर्तनं कर्तुं शक्नोति, तर्हि वयम् अध्यापकाः अपि परिवर्तनं कर्तुं शक्नुमः। अतः अस्माकं विश्वविद्यालयद्वारा, कुलपतिद्वारा, अध्यापकैद्वारा यत् आयोजनं कृतमस्ति, व्याख्यानमालायाः उत्तमम् आयोजनम् अस्ति। सर्वेषां सहकारेण सर्वे सहकारं ददति, निरभिमानिनः सन्ति। अतः एतादृशं महत् कार्यं वयं कर्तुं शक्नुमः। किन्तु महत् कार्यम् अद्य आरभ्य, यथा अभ्यासक्रमे आसीत्, अद्य आरभ्य अहं प्रतिदिनं पञ्चवाक्यानि वदामि। कस्यां भाषायां? संस्कृत भाषायां। मत्तः परिवर्तनं करोमि। यथा गुजराते संस्कृत परिवाराः सन्ति। नडियादे श्री कृष्ण प्रसाद निरोलाजी महोदयस्य पत्नी शारदा भगिनी, द्वौ पुत्रौ भास्करः दिवाकरः संस्कृतेन व्यवहारं कुर्वन्ति स्वगृहे, अन्यत्रापि। तथैव सतीशाई गज्जर महोदय अस्ति, महोदय भार्या अस्ति गायत्री भगिनी। सतीश भाई 10वीं कक्षा पर्यन्तं पठितवान् अस्ति, किन्तु यथा व्याकरण आचार्यः अपि यादृशं ज्ञानं तस्य समीपे न भवति, तादृशं वैयाकरणसदृशः ज्ञानम् अस्ति। अर्थात् संस्कृत परिवार अस्ति, पुत्री अस्ति, सापि संस्कृत भाषायां व्यवहारं करोति। अतः अद्य यद् घनश्याम भाई निदर्शनं किञ्चित् मार्गदर्शनं कारितवान् अस्ति, वयं तस्य अनुकरणं कुर्मः, तस्य पालनं कुर्मः। कारणम् अस्माकं विश्वविद्यालये अभ्यासं पुस्तिका अस्ति, पुस्तकं पाठयामः। छात्राः तु वयं पाठयामः, पठन्त्येव। मम अनुभवः अस्ति, मम महाविद्यालये संस्कृतं मुख्यविषयः नास्ति, तथापि अहं प्रतिदिनं मम वर्गे 10 पर्यन्तं संस्कृतेन वदामि। अहं प्रार्थनां कारयामि, प्रतिदिनम् एकं गीतं गापयामि, शब्दस्य रूपं गापयामि। यथा
रामः रामौ रामः प्रथमा रामः रामौ रामः प्रथमा रामं रामौ रामान् द्वितीया रामेण रामाभ्यां रामैः तृतीया रामाय रामाभ्यां रामेभ्यः चतुर्थी रामात् रामाभ्यां रामेभ्यः पञ्चमी रामस्य रामयोः रामानां षष्ठी रामे रामयोः रामेषु सप्तमी हे राम हे रामो हे रामा संबोधनम् वयं नूतन पद्धत्या व्याकरणं पाठयामः न वदामः व्याकरणं पाठयामि किन्तु मम वर्गे प्रायः शताधिकछात्राः भवन्ति सर्वेषां कंठे अस्ति अहं वर्गं गच्छामि बहिः छात्राः भवन्ति अथवा तो वर्गात् बहिः गच्छामि तदा छात्राः हास्यनपि वदन्ति कि भरतभाई महोदय गच्छति गायामः वयं ते गायन्ति अहं शृणोमि अहं वदामि मम गौरवमस्ति कारणं भवन्तः वदन्ति व्याकरणं रामस्य शब्दस्य रूपाणि कंठस्थी सन्ति न कंठस्थं कृतवान् ते छात्राः किन्तु कंठे सन्ति मस्तिष्के सन्ति अर्थात् ते यदा बीएड् कर्तुं गच्छन्ति तदा मम स्मरणं कुर्वन्ति भरतभाई भवान् पाठितवान् आसीत् तत् अस्माकं जीवने इदानीं बहु उपयोगी भवति अनन्तरं ते शिक्षकाः भवन्ति तदानीमपि मम स्मरणं कुर्वन्ति अभिनन्दनं ददाति अस्माकं जीवने बहु उपयोगी अस्ति इदानीं वयं संस्कृतमाध्यमेन पाठयामः अर्थात् इदानीं बहवः शिक्षकाः संस्कृतमाध्यमेन स्वविद्यालये पाठयन्तः सन्ति तादृशाः शिक्षकाः सन्ति अस्माकं समीपे तादृशं ज्ञानं नास्ति किन्तु सन्ति तादृशाः बहवः शिक्षकाः अधिकं तु न वदामि किन्तु यद् मासत्रयस्य अभ्यासक्रमः अस्ति एतत् पुस्तकं भाषाप्रवेशः किन्तु एकमासस्य अभ्यासक्रमस्य निर्देशनं घनश्यामभाई कारितवान् यथा विभक्तिज्ञानं प्रथमा द्वितीया तृतीया प्रथमा नाम किमस्ति कर्ता द्वितीया कर्म तृतीया करणं चतुर्थी संप्रदानं पंचमी अपादानं षष्ठी संबंध सप्तमी अधिकरणम् अन्ते संबोधनम् वयम् एतादृशी पद्धत्या पाठयामः तदा अवश्यं समाजे परिवर्तनम् आगमिष्यति वयं वदामः भारतं विश्वगुरु भवेत् किन्तु कदा भवेत् केन पद्धत्या भवेत् कथं भवेत् तत्र अस्माकम् अपि दायित्वम् अस्ति संस्कृत माता दुखिता अस्ति मम पुत्रः मां न स्मरन्ति यथा कोऽपि गुजराती युवकः अमेरिकां गच्छति 5 वर्षानन्तरं कर्णावतीम् आगच्छति स्वमात्रा सह वार्तालापं करोति आङ्ग्लमाध्यमेन आङ्ग्लभाषायां तदा माता वदति अरे पुत्र किं वदति अहं किमपि न जानामि माता दुखिता भवति कारणं गुजराती भाषायां सः पुत्रः न वदति तदा मातुः मनसि दुःखं भवति तथैव संस्कृत मातुः मनसि अपि दुःखं भवति सा माता बहु दुःखिता अस्ति वयं वदामः देवभाषा अस्ति किन्तु वयं किं देवभाषां वदामः न तर्हि अद्य आरभ्य अहं संस्कृतं वदिष्यामि अद्य आरभ्य अहम् एकां कथां पठिष्यामि संस्कृतकथाम् अद्य आरभ्य अहं 10 वाक्यानि लिखामि संस्कृतेन अद्य आरभ्य अहं भाषाप्रवेशस्य एकं पाठं पठिष्यामि एकमासानन्तरम् अहं वर्गं गच्छामि तदा अहं 10 निमेषपर्यन्तं संस्कृतभाषायां वदिष्यामि तत्र अध्यापकस्य दायित्वं बहु नास्ति न्यूनमस्ति अत्र तु निदर्शनमासीत् यतः केवलं घनश्यामभाई एव वदति किन्तु वर्गे तु शिक्षक एकं वाक्यं वदति अस्माकं पुरतः 50 छात्राः भवन्ति ते छात्राः वदन्ति अधिकं यथा मम नाम भरतः भवतः नाम किं
दश छात्र अभ्यासं कुर्वन्ति क्रमानुसारं वदन्ति तो अस्माकं दायित्वं तु केवलं 5 निमेषस्य अर्धघण्टा दायित्वम् अर्थात् वदन्ति छात्राः। अर्थात् बहु सरलम् अस्ति, केवलम् अस्माकं समीपे समयदानम् आवश्यकम्। अद्य आरभ्य निश्चयं कुर्मः, अहं संस्कृतमातुः कृते केवलम् अर्धघण्टा ददामि। इदानीं समयः 5:15 अभवत्, अतः समयः जातः, अधिकं न वदामि, किन्तु एतत् व्याख्यानम्, एषा व्याख्यानमाला कदा सार्थकं भविष्यति, कदा सार्थकं भविष्यति? यदा वयं सर्वे एकीभूय निश्चयं कुर्मः, मम धर्मः अस्ति संस्कृत धर्मः, सर्वधर्मान् परित्यज्य संस्कृतं शरणं व्रज, ईश्वरपि प्रसन्न भविष्यति। एतत् कार्यं भगवतः कार्यमस्ति, एतत् कार्यं संस्कृत महात्व कार्यमस्ति, एतत् कार्यं राष्ट्रस्य कार्यमस्ति, एतत् कार्यं समाजस्य कार्यमस्ति, एतत् कार्यं ममापि अस्ति। अतः इदानीं बहवः जनाः शिबिरं प्रति आगच्छन्ति, संस्कृतं पठन्ति, संस्कृतभाषायां वदन्तः सन्ति। तथैव वयमपि प्रयत्नं कुर्मः। यत्ने कृते यदि न सिद्ध्यति कुत्र दोषः? प्रयत्नः आवश्यकः, प्रयत्नं कुर्मः, अवश्यं सफलता प्राप्ता भविष्यति एव, तत्र न काचित् शङ्का, न कश्चित् सन्देहः। अन्ते एका पंक्ति वदामि अहं। नरसिंह मेहता लिखितम् एकं गुजराती भजनम् अस्ति, तस्य संस्कृते अहं पंक्ति वदामि। वैष्णवजनं तु एनं ब्रूमः, वैष्णवजनं तु एनं ब्रूमः, देवभाषां यो जानाति रे, देवभाषां यो जानाति रे, पठति नित्यं देवभाषां, पठति नित्यं देवभाषां, वदति नित्यं देवभाषां, अभिमानं नो कुरुते रे, अभिमानं नो कुरुते रे। अन्ते घनश्याम भुजबळ महोदयः बहु सुन्दरं निदर्शनं कारितवान्। महेशभाई पटेलः सञ्चालक रूपेण बहु सम्यक् कार्यं करोति। दिलीपभाई चव्हाण महोदयः परिचयं कारितवान्। अद्य संस्कृत माध्यमेन प्रारम्भं कृतवान्, अर्थात् परिचयः दत्तवान्। अतः एतत् सत्रम् अद्य आरभ्य किञ्चित् किञ्चित् वयं प्रारम्भं कुर्मः। यदा परिचय प्रदानं कुर्मः संस्कृत भाषायां कुर्मः, आभारविधिं कुर्मः संस्कृत भाषायां कुर्मः। अस्माकं गुजराते इदानीं कुलपतयः संस्कृतानुकूलाः सन्ति, तेषां रुचिः अस्ति, सहायं कुर्वन्ति, सर्वकारः अस्माकम् अनुकूलः अस्ति। किमर्थं वयम् एतत् कार्यं शीघ्रं न कुर्मः? इदानीम् ईश्वरः सुवर्णः अवसरं दत्तवान् अस्ति। अन्ते भवतां सर्वेषां पुरतः अहं धन्यवादं समर्पयामि। जयतु संस्कृतं, जयतु भारतं। नमो नमः। धन्यवादाः। भवान् बहु उत्तमरीत्या उक्तवान्। अस्माकं मध्ये संस्कृतभारत्याः पश्चिमविभागस्य संगठनमन्त्रीवर्याः माननीयाः संजय पालीवाल महोदयाः महोदयेभ्यः निवेदनं मार्गदर्शनं पालीवाल महोदय। नमो नमः महोदय। हरि ओम्। ध्वनिः आगच्छति खलु? आगच्छति महोदय। हरि ओम्। चित्रं नागच्छति महोदय, ध्वनिः आगच्छति, चित्रं नागच्छति।
आयोजक श्री राजेश भाई व्यास महोदय भी धन्यवादं समर्पयामि विश्रुतवान् પાલીવાલ મહોદય મહેશભાઈ, આપણે વિષ્ણુભાઈ ત્રિવેદી અને જાગૃતિબેન શાહ પણ છે. જો પાલીવાલ સાહેબ ન હોય તો બંને મહાનુભાવ. માનનીય જાગૃતિ ભગિની પ્રતિભાવમ દદાતુ. મારે બોલવાનો અવાજ આવે છે મેડમ? નમો નમઃ. નમો નમઃ. અહમ કિંચિત કથયितुम् इच्छामि. अधुना संस्कृत सुंदर प्रवचन, संस्कृत अनुरागी, संस्कृत से सुंदर प्रवाह, अतीव रमणीय श्रवणम अनुभवामि अहम. થોડું ગુજરાતીમાં કહીશ. સંસ્કૃતની આ સરસ એક વાત ઝરણાની જેમ વહી રહી છે. શક્ય તેટલું આપણે પણ વિદ્યાર્થીઓ માટે યોગદાન આપવાનું ઈચ્છીએ તો જરૂર સંસ્કૃતને આપણે ફરીથી સુવાસિત બનાવી શકીશું. અને ઘનશ્યામભાઈ ભુજવિયા સુંદર રીતે ભાષા પ્રવેશ આપણા અભ્યાસક્રમમાં છે જ, એને ફરીથી સુંદર મઠારે આપ્યું. ખૂબ ખૂબ આભાર ઘનશ્યામભાઈ. ભરત વ્યાસ સાહેબ, એમણે પણ થોડીક લાંબી વાત પણ સરસ આપણને ઇંગિત કર્યા કે આપણે કોશિશ કરી શકીએ છીએ સંસ્કૃતને ઉજાગર કરવામાં, અને આરંભ તો કરવો જ રહ્યો તો થોડી હિંમત કરી લઈશું. અને વિદ્યાર્થીઓ માટે અને સૌ પ્રથમ તો આપણા માટે જ છે સંસ્કૃતને ઉજાગર કરવાનો આ એક સુંદર અવસર છે. સુંદર આ આયોજન કરનારા સર્વેનો ખૂબ આભાર. અને સુંદર આપણને જે વક્તા મળી રહ્યા છે, રસપાન કરાવી રહ્યા છે, એ સર્વેનું આપણે યુનિવર્સિટી અને સર્વે વ્યવસ્થાપક સંચાલક શ્રીઓ તરફથી અંતઃકરણપૂર્વક આભાર વ્યક્ત કરું છું. અસ્તુ. નમો નમઃ સર્વેભ્યઃ. धन्यवादः. हाँ, इमानजय पालीवाल महोदयः अस्माकं मध्ये सन्ति एव. महोदयाय पुनः निवेदनम्. महेश भाई, समयः जातः, वयं परश्वः वार्तां कुर्मः, चिन्ता नास्ति. आं महोदय. नेट्वर्क् समस्या आसीत्, इदानीं बहिः आगतवान् किञ्चित् वातायने, परम् इदानीं विलम्बः जायमानः अस्ति, अतः मास्तु, परश्वः एव वार्तां कुर्मः वयं. अस्तु, क्षम्यताम्. तदा अहं दिलीप महोदयाय निवेदनं करोमि. अस्य व्याख्यानस्य आभारविधिं करोतु. दिलीप महोदय. आम्, नमो नमः. अस्मिन् व्याख्याने श्री घनश्याम भोजविया महोदय भाषाप्रवेशपुस्तकस्य पाठनविधि बहु उत्तमरीत्या अस्मान् पाठितवान्. अतः अहं महोदयस्य ऋणं स्वीकरोमि. अनन्तरं भरतव्यास महोदयेन अपि बहु सम्यक् रीत्या उत्तमरीत्या अध्यक्षीय उद्बोधनं कृतः. व्यास महोदयस्य अपि ऋणम् अहं स्वीकरोमि. अस्मिन् व्याख्याने ये अध्यापकजनाः सन्ति, छात्राः सन्ति, तेषामपि ऋणम् अहं स्वीकरोमि. नमो नमः. धन्यवादः. मित्राणि, श्वः मेहुल शाह महोदयस्य स्वामिनः विवेकानन्दस्य शिक्षण विचारान् संस्कृत सन्दर्भः इत्यस्य विषये व्याख्यानं भविष्यति. तदा पुनः श्वः व्याख्यानसमये मिलामः. ततः नमो नमः. नमो नमः.